नक्षत्रयमेतिराजा यस्मिन्नेव विशुद्धन्तु देवाः तदस्य चित्रकं हविजायजाम ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वः ॐ भं तस्कस्यान्वेषी अन्यमस्ति दिजातर्मो देवी ॐ नमो भगवते रुद्राय भं वं हृदिग्भागे हृदये नमः ॐ भूर्भुवस्वः ॐ गं तत्त्वायामि ब्रह्मणान्तरानस्सदाशास्ते यजमानः अहेणवानवर्णे होर्तुसमानाय प्रभोषेः ॐ नमो भगवते रुद्राय गं वं पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्वः ॐ वं आनोनिभ्यश्चितरिवृत्रिवृहद्रिप्रव्याह यज्ञम् ॐ नमो भगवते रुद्राय वां वों वायुविभागे वायवे नमः ॐ भूर्भुवस्वः ॐ तें मनस्तरोषिप्रदः प्रजां दोषीमहि इन्द्राणि देवी सुमन्त्राः कविशस्त्वावहन्त्वेनाराजन् हविषा मादयस्व कर्णाभ्यां नमः అయిన తర్వాత కూర్చొని చెప్పండి लोमानि हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि इन्द्रो मे बले शिरः बलगं हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि पर्जन्यो मे मूर्धिश्चिरः मूर्धा हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि नमस्ते रुद्रमण्यवदोदशवे नमः नमस्ते अस्तधर्मणे महाभ्यां नमः यादिशुशुनमाशभोभवे नमः शिवाय यादेर्त्रिवादनो घोरामार्गासिनी यास्तमाशुद्धमयातिहन्तामिजामशैः यामिशङ्करिहन्तहस्ते दर्शस्तने शिवाङ्करददां कुर्वाय सर्वानाशनाधान्यः असौयस्ताम्रोहरणोपृसमग्रः यजेवानुदाब्दोषिषुदासाजुनोमेषामेषामेः असंव्योपसर्वदनेलक्रियोन्योहितः देवगोपादशन्नसन्नहाद्यः विश्वाभूतामदुष्टप्रजातनः स्त्रीलक्रिवनिसहस्राक्षाय मेषे अधोये सत्त्वा